हरि ओम। सर्वेभ्यः भागवत रस रसिकेभ्यः सुप्रभातम्। नमांसि भूयांसि। शौनकादय ऋषीन् श्री सूत मुनि कामस्य अर्थं बोधयन् कथयति। किं कथयति इति? कामस्य नेन्द्रियप्रीतिर् लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः नार्थो यश्चेह कर्मभिः। सूत आह, हे ऋषिगण, कामस्य नेन्द्रिय प्रीतिर्, कामस्य अर्थ है लक्ष्यम वा इंद्रियाणां तृप्ति ही नैव अपितु लाभो जीवेत यावता, यावता जीवेत लाभो, यावत पर्यंतम जीवनम अस्ति अथवा जीवन निर्वाह कर्मणम एव अस्ति, तस्य संरक्षणम एव, तस्य जीवनस्य संरक्षण करणम एव अस्ति। सूतेन कथितं कामस्य अर्थः इन्द्रियाणां तृप्तिकरणं न अपितु जीवनस्य निर्वाहकरणम् अस्ति। जीवस्य तत्त्वजिज्ञासा, जीवस्य फलं, जीवनस्य फलं अर्थो वा तत्त्वजिज्ञासा अस्ति, तदेव जीवनं सफलं भवति यदि तस्मिन् जीवने अथवा तस्मिन् जीवे तत्त्वजिज्ञासा अस्ति, ब्रह्मजिज्ञासा अस्ति। नार्थो यश्चेह कर्मभिः, अर्थात बहुभिः कर्मभिः स्वर्गादि प्राप्तिः नास्ति फलम्, जिज्ञासा फलमेव अस्ति जीवनस्य लक्ष्यम्, जीवनस्य प्राप्ति। कथनस्य भावोऽयं यत् वस्तुतः तत्त्वजिज्ञासा ब्रह्मजिज्ञासा एव जीवस्य लक्ष्यमस्ति, स्वर्गप्राप्तिः न, अतः जीवेन तन्निमित्तमेव प्रयासः करणीयः इति। नमो नमः, धन्यवादाः।